హరి ఓం. శ్రీమన్నారాయణీయము 92వ దశకము కర్మ మిశ్ర భక్తి స్వరూపము. వేదై సర్వాణి కర్మాణ్య వేదై సర్వాణి కర్మాణ్య ఫలపరతయా వర్ణితానీతి బుద్ధ్వా ఫలపరతయా వర్ణితానీతి బుద్ధ్వా తాని త్వయ్యర్పితాన్యేవ హి సమనుచరన్యాని నైష్కర్మ్యమీశ మా భూద్వేదైర్నిషిద్ధే కుహచిదపి మనః కర్మ వాచాం ప్రవృత్తిః దుర్వర్జం చేదవాప్తం తదపి ఖలు భవత్యర్పయే చిత్ప్రకాశే వేదై సర్వాణి కర్మాణ్య ఫలపరతయా వర్ణితానీతి బుద్ధ్వా తాని త్వయ్యర్పితాన్యేవ హి సమనుచరన్యాని నైష్కర్మ్యమీశ మా భూద్వేదైర్నిషిద్ధే కుహచిదపి మనః కర్మ వాచాం ప్రవృత్తిః దుర్వర్జం చేదవాప్తం తదపి ఖలు భవత్యర్పయే చిత్ప్రకాశే యస్త్వన్యః కర్మయోగ స్తవ భజనమయస్తత్ర చాభీష్టమూర్తిం హృద్యాం సత్వైకరూపాం దృశది హృది మృది క్వాపి వా భావయిత్వా పుష్పైర్గంధైర్నివేద్యైరపి చ విరచితైః శక్తితో భక్తిపూతైః నిత్యం వర్యాం సపర్యాం విదధయి విభో త్వత్ప్రసాదం భజేయం యస్త్వన్యః కర్మయోగస్తవ భజనమయస్తత్ర చాభీష్టమూర్తిం హృద్యాం సత్వైకరూపాం దృశది హృది మృది క్వాపి వా భావయిత్వా పుష్పైర్గంధైర్నివేద్యైరపి చ విరచితైః శక్తితో భక్తిపూతైః నిత్యం వర్యాం సపర్యాం విదధయి విభో త్వత్ప్రసాదం భజేయం స్త్రీశూద్రాస్త్వత్కదాది శ్రవణ విరహితా ఆసతాం తే దయార్హా త్వత్పాదాసన్నయాతాన్ ద్విజకులజనుషో హంత శోచామ్యశాంతాన్ వృత్యర్థం తే యజంతో బహుకథితమపి
बहुकथितमपि त्वामनाकर्णयन्तो त्वामनाकर्णयन्तो दृप्ता विद्याभिजात्यैः दृप्ता विद्याभिजात्यैः किमु न विदधते किमु न विदधते तादृशं मा कृथा मां तादृशं मा कृथा माम् स्त्रीशूद्रास्त्वत्कथादि श्रवणविरहिता आसतां ते दयार्हाः त्वत्पादासन्नयातान् द्विजकुलजनुषो हन्त शोचाम्यशान्तान् वृत्त्यर्थं ते यजन्तो बहुकथितमपि त्वामनाकर्णयन्तो दृप्ता विद्याभिजात्यैः किमु न विदधते तादृशं मा कृथा माम् पापोऽयं कृष्णरामेत्यभिलपति पापोऽयं कृष्णरामेत्यभिलपति निजं गूहितुं दुश्चरित्रं निजं गूहितुं दुश्चरित्रं निर्लज्जस्यास्य वाचा निर्लज्जस्यास्य वाचा बहुतरकथनीयानि मे विघ्नितानि बहुतरकथनीयानि मे विघ्नितानि भ्राता मे वन्ध्यशीलो भ्राता मे वन्ध्यशीलो भजति किल सदा विष्णुमित्थं बुधांस्ते भजति किल सदा विष्णुमित्थं बुधांस्ते विन्दन्त्युच्चैर्हसन्ति विन्दन्त्युच्चैर्हसन्ति त्वयि निहितमतिंस्तादृशं मा कृथा माम् त्वयि निहितमतिस्तादृशं मा कृथा माम् पापोऽयं कृष्णरामेत्यभिलपति निजं गूहितुं दुश्चरित्रं निर्लज्जस्यास्य वाचा बहुतरकथनीयानि मे विघ्नितानि भ्राता मे वन्ध्यशीलो भजति किल सदा विष्णुमित्थं बुधांस्ते निन्दन्त्युच्चैर्हसन्ति त्वयि निहितमतिंस्तादृशं मा कृथा माम् श्वेतच्छायं कृते त्वां श्वेतच्छायं कृते त्वां मुनिवरवपुषं प्रीणयन्ते तपोभिः मुनिवरवपुषं प्रीणयन्ते तपोभिः त्रेतायां सृक्स्रुवाद्यङ्किता स्त्रेतायां सुवाद्यङ्किता मरुणतनुं यज्ञरूपं यजन्ते यज्ञरूपं यजन्ते सेवन्ते सेवन्ते विलसदरिगदं विलसदरिगदं द्वापरे श्यामलाङ्गं नीलं संकीर्तनाद्यैरिह नीलं संकीर्तनाद्यैरिह कलिसमये मानुषास्त्वां भजन्ते कलिसमये मानुषास्त्वां भजन्ते श्वेतच्छायं कृते त्वां मुनिवरवपुषं प्रीणयन्ते तपोभिः त्रेतायां सृक्स्रुवाद्यङ्कितमरुणतनुं यज्ञरूपं यजन्ते सेवन्ते तन्त्रमार्गैर्विलसदरिगदं द्वापरे श्यामलाङ्गं
नीलं संकीर्तनाद्यैरेह कलिसमये मानुषास्त्वां भजन्ते सोऽयं कालेय कालो सोऽयं कालेय कालो जयति मुररिपो यत्र संकीर्तनाद्यैः जयति मुररिपो यत्र संकीर्तनाद्यैः निर्यत्नैरेव मार्गैरखिलदा निन्यत्यैव रेव मार्गैरखिलदा न चिरात् त्वत्प्रसादं भजन्ते न चिरात् त्वत्प्रसादं भजन्ते जातास्त्रेता कृतादावपिः जातास्त्रेता कृतादावपिः किल कलौ सम्भवं कामयन्ते किल कलौ सम्भवं कामयन्ते दैवात् तत्रैव जातान् दैवात् तत्रैव जातान् विषयविष रसैर्मा विभो वञ्चयास्मान् विषयविषरस्मैर्मा रसैर्मा रसैर्मा विभो वञ्चयास्मान् सोऽयं कालेय कालो जयति मुररिपो यत्र संकीर्तनाद्यैः निर्यत्नैरेव मार्गैरखिलदा न चिरात् त्वत्प्रसादं भजन्ते जातास्त्रेता कृतादावपिः किल कलौ सम्भवं कामयन्ते दैवात् तत्रैव जातान् विषयविष रसैर्मा विभो वञ्चयास्मान् भक्तास्तावत् कलौ भक्तास्तावत् कलौ स्युर्द्रमिलभुवि ततो स्युर्द्रमिलभुवि ततो भूरिसस्तत्र चोच्चैः भूरिसस्तत्र चोच्चैः कावेरीं ताम्रपर्णीमनु किल कावेरीं ताम्रपर्णीमनु किल कृतमालां च पुण्यां प्रतीचीं कृतमालां च पुण्यां प्रतीचीं हा मामप्येतदन्तर्भवमपि च हा मामप्येतदन्तर्भवमपि च विभो किञ्चिदं चद्रसं विभो किञ्चिदं चद्रसं त्वय्याशापाशैर्निबध्य त्वय्याशापाशैर्निबध्य भ्रमयन भगवन् भ्रमयन भगवन् पूरय त्वन्निषेवाम् पूरय त्वन्निषेवां भक्तास्तावत् कलौ स्युर्द्रमिलभुवि ततो भूरिसस्तत्र चोच्चैः कावेरीं ताम्रपर्णीमनु किल कृतमालां च पुण्यां प्रतीचीं हा मामप्येतदन्तर्भवमपि च विभो किञ्चिदं चद्रसं त्वय्याशापाशैर्निबध्य भ्रमयन भगवन् पूरय त्वन्निषेवाम् दृष्ट्वा धर्मद्रुहं तं दृष्ट्वा धर्मद्रुहं तं कलिमपकरुणं प्राङ्महीक्षित् परीक्षित् हन्तुं व्याकृष्टखड्गोऽपि न हन्तुं व्याकृष्णखड्गोऽपि न विनिहतवान् सारवेदी गुणांशात् विनिहतवान् सारवेदी गुणांसात् त्वत्सेवाद्याशु सिद्ध्येद सदिह त्वत्सेवाद्यासु सिद्ध्येद
सदिह न तथा त्वत्परे चैष भीरुः न तथा त्वत्परे चैष भीरुः यत्तु प्रागेव रोगादिभिरपहरते यत्तु प्रागेव रोगादिभिरपहरते तत्र शिक्षयैनं तत्र शिक्षयैनं दृष्ट्वा धर्मद्रुहं तं कलिमपकरुणं प्राङ्महीक्षित् परीक्षित् हन्तुं व्याकृष्णखड्गोऽपि न विनिहतवान् सारवेदी गुणांशात् त्वत्सेवाद्यासु सिद्ध्येद सदिह न तथा त्वत्परे चैष भीरुः यत्तु प्रागेव रोगादिभिरपहरते तत्र शिक्षयैनं गङ्गा गीता च गायत्र्यपि च गङ्गा गीता च गायत्र्यपि च तुलसिका गोपिका चन्दनं तत् तुलसिका गोपिका चन्दनं तत् सालग्रामाभिपूजा सालग्रामाभिपूजा परपुरुष तथैकादशी नामवर्णाः परपुरुष तथैकादशी नामवर्णाः एतान्यष्टाप्ययत्नान्ययि एतान्यष्टाप्ययत्नान्ययि कलिसमये त्वत्प्रसाद प्रवृद्ध्या कलिसमये त्वत्प्रसाद प्रवृद्ध्या क्षिप्रं मुक्तिप्रदानीत्यभिदधुः क्षिप्रं मुक्तिप्रदानीत्यभिदधुः ऋषयस्तेषु मां सज्जयेथाः ऋषयस्तेषु मां सज्जयेथाः गङ्गा गीता च गायत्र्यपि च तुलसिका गोपिका चन्दनं तत् सालग्रामाभिपूजा परपुरुष तथैकादशी नामवर्णाः एतान्यष्टाप्ययत्नान्ययि कलिसमये त्वत्प्रसाद प्रवृद्ध्या क्षिप्रं मुक्तिप्रदानीत्यभिदधुः ऋषयस्तेषु मां सज्जयेथाः देवर्षीणां पितॄणामपि देवर्षीणां पितॄणामपि न पुनर्ऋणी किङ्करो वासभूमन् न पुनः ऋणी किङ्करो वासभूमन् योऽसौ सर्वात्मना त्वां योऽसौ सर्वात्मना त्वां शरणमुपगतः सर्वकृत्यानि हित्वा शरणमुपगत् सर्वकृत्यानि हित्वा तस्योत्पन्नं विकर्माप्यखिलमपनुदस्येव तस्योत्पन्नं विकर्माप्यखिलमपनुदस्येव चित्तस्थितस्त्वं चित्तस्थितस्त्वं तन्मे पापोद्धतापान् तन्मे पापोद्धतापान् पवनपुरपते रुन्धि भक्तिं प्रणीयाः पवनपुरपते रुन्धि भक्तिं प्रणीयाः देवर्षीणां पितॄणामपि न पुनर्ऋणी किङ्करो वासभूमन् योऽसौ सर्वात्मना त्वां शरणमुपगतः सर्वकृत्यानि हित्वा तस्योत्पन्नं विकर्माप्यखिलमपनुदस्येव चित्तस्थितस्त्वं तन्मे पापोद्धतापान् पवनपुरपते रुन्धि भक्तिं प्रणीयाः
కర్మ మిశ్ర భక్తి స్వరూపము అను 92వ దశకము సమాప్తము. నారాయణ నారాయణ గోవింద శ్రీమన్నారాయణ నారాయణ గోవింద నారాయణ నారాయణ గోవింద లక్ష్మీ నారాయణ నారాయణ గోవింద. హరి ఓం. హరి ఓం.